अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। अहं संस्कृतेन आङ्ग्लमाध्यमेन च वक्तुं शक्नोमि। भवन्तः सर्वे जानन्ति केरलीयाः तु हिन्दी मध्ये बहु वीक् भवन्ति इति। अतः ऐ एम् फ्रम् केरला, सो ऐ केन् नाट् फ्लुयेण्ट् बट् केन् मेनेज् इन् बिट्वीन् ऐ केन् आड् हिन्दी। वस्तुतः मम तु यूनिवर्सल् ऐडियास् फ्रम् ट्रेडिशनल् नालेज् सिस्टम् तदेव मम वस्तुतः विषयः तत्र नालेज् मैनिङ्ग् इति। इदानीम् अर्णव महोदयेन प्रश्नद्वयम् उपस्थापितम्। अत्र अर्जुनस्य पिता कः अथवा कस्य पिता अर्जुनः इति कथं ज्ञातुं शक्यते इति। सो वेन् वी गेट् सच् क्वश्चन्स् संस्कृते वयं किं चिन्तयामः, यदि शास्त्रे किमपि सोल्यूशन् तत्र अस्ति वा इति चिन्तयामः। संस्कृते शास्त्रे किमपि दत्तं वा, व्याकरणे वा, मीमांसायां वा, कुत्रचित् एवमस्ति वा इति वयं चिन्तयामः। किमर्थं प्रश्नद्वयं मया स्वीकृतम् इत्युक्ते मम विषयः अपि सम्बद्धः अस्ति इति कारणेन। तत्तु कथमिति कथयामि। तर्हि एतावत्पर्यन्तं संस्कृतं सङ्गणकम् इति वदामश्चेत् इमिडियेट्लि वी से दिस् नो मेशीन् ट्रान्स्लेशन्, मोर्फोलजिकल् अनलैसर्, इदानीं शब्दविश्लेषकम् इत्यादिकम् उच्यते। किन्तु तावता पर्याप्तं भवति वा, इतोपि अग्रे अस्माभिः चिन्तनीयं वा इति इदानीं चिन्तनीयं। किमर्थम् इत्युक्ते गत 20 वर्षेभ्यः वयं तदेव कुर्मः। इदानीं किञ्चित् अग्रे गन्तव्यं वा यदि शास्त्रज्ञैः अस्माभिः चिन्तनीयं। संस्कृतस्य भाषाक्षेत्रे बहु कार्यं कृतम् अस्माभिः, भाषाविश्लेषणम्, अनुवादः इत्यादिकं। ततोपि अधिकम् इदानीं शास्त्रं, संस्कृतं न केवलं भाषा। वस्तुतः किमर्थं संस्कृतम् अधुनापि तिष्ठति इत्युक्ते तत्र शास्त्रं, संस्कृतं नाम शास्त्रम् इति कारणेन। अतः एतावत्पर्यन्तम् अस्माभिः किं कृतम् इत्युक्ते शास्त्राणां प्रिसर्वेशन् कृतम् अस्माभिः। प्रिसर्वेशन् कृतं, पुनः लाङ्ग्वेज् अण्डर्स्टाण्डिङ्ग् कृतं, भाषायाः विश्लेषणं कृतम् एतावत्पर्यन्तं। किन्तु यदि ज्ञानविषये स्वीक्रियते चेत्, नालेज् अत्यल्पमेव तद्विषये अस्माभिः प्रयासः कृतः, तदपि सङ्गणकक्षेत्रे। इदानीं तत्तु अर्णव महोदय अनन्तरम् उत्तरं ममेव जातमिति तत्र कनेक्षन् एव अस्ति मम प्रेसेण्टेशन् इति। तत्र अत्यल्पं चिन्तितं। किन्तु इदानीम् अस्माभिः किं करणीयम् इत्युक्ते नालेज् एक्स्ट्राक्षन्, पुनः ज्ञानस्य संवर्धनं कथं कर्तुं शक्यते। अस्माकं शास्त्रग्रन्थेषु यद् ज्ञानं विद्यते तस्य कथं तत्तु निष्कास्य, कथं तत् स्वीकृत्य, हौ केन् वि रेप्रेसेण्ट् इन् अनदर् वे, इन् ए मोडर्न् वे, तत्तु मैन्युवली वा भवतु अथवा आर्टिफिशियल् इण्टेलिजेन्स् द्वारा वा भवतु, हौ केन् वि डू दट्, दट् इस् द तदेव इदानीम् अस्माभिः चिन्तनीयं भवति। दट् इस् द टापिक् नौ वी हेव् टु डिस्कस्। अत्र पश्यन्तु, एतत् अस्माकं शास्त्रम् इदानीम् IKS इति उच्यते, इण्डियन् नालेज् सिस्टम् इति सर्वत्र वर्तते। इदानीं NEP अनन्तरं सर्वत्र चर्चाविषयः IKS इत्यस्ति। IKS कुत्र अस्ति इत्युक्ते IKS अस्माकं संस्कृते अस्ति। पश्यन्तु, तत्र विद्यास्थानानि इत्युच्यते, 18 विद्यास्थानानि। तत्र 4 वेदाः, वेदाङ्गानि, उपाङ्गानि, उपवेदाः, शास्त्राणि, व्याकरणं, मीमांसा, एतादृशं तु अस्माकं शास्त्रसम्पत्तु वि केनाट् कौण्ट् इवन्। तर्हि किन्तु एतेषाम् उपयोगः वस्तुतः अस्माभिः क्रियते वा न वा? वस्तुतः नास्ति, अत्यन्तम् अल्पमेव अस्माकम् उपयोगः क्रियते। तर्हि तदर्थं प्रथमस्तरः इदानीम् अस्माकं सविधे यदस्ति तस्य उपयोगः, पुनः तस्य अन्यशास्त्रेषु तस्य एक्स्टेन्शन्, देन् भाषासु कथं कर्तुं शक्यते, विश्वव्यापी कथं भवेत् इति अस्माभिः चिन्तनीयं। तदर्थं इदानीं पश्यामः अस्माकं नालेज् टेक्नालजि किं किम् अस्ति इति। इदानीं नेक्स्ट् किम् इति, इदानीं मेशीन् ट्रान्स्लेशन् मया उक्तं। नेक्स्ट् यथा अर्णव महोदयेन उक्तं प्रश्न उत्तरं, क्वश्चन् आन्सरिङ्ग् कथं भवेत्, तत्र नालेज् कुत्र अस्माभिः अवधानं देयम् इत्युक्ते ज्ञानविषये अवधानं देयं। तर्हि किं किम् अस्माकं शास्त्रे वर्तते इत्युक्ते शास्त्रपद्धतिः। तत्र मल्हार् कुलकर्णी महोदयैः उक्तं, वर्केडि महोदयेन लिखितः ग्रन्थः शास्त्रपद्धतिः इति। इत्युक्ते कथम् अस्माकं शास्त्रं प्रवर्तते इति सुष्ठु प्रतिपादितमस्ति।
तस्मिन् ग्रन्थे पुनः वादपद्धतिः डिबेट् डिसाम्बिग्युवेशन् मेथड्स् भवन्तः जानन्ति वाक्यपतिं भर्तृहरिः इति दार्शनिकः अस्ति वैयाकरणः च तेन लिखितं तत्र संयोगो विप्रयोगश्च इति समीचीनरीत्या कथं वर्ड् सेन्स् डिसाम्बिग्युवेशन् करणीयमिति तत्र उक्तमस्ति पुनः तन्त्रयुक्तिः इति भवन्तः सर्वे श्रुतवन्तः स्युः तन्त्रयुक्तिः शास्त्रा मैपिङ्ग् इति इदानीम् अधुना एवं कश्चन विषयः कस्मिंश्चित् विषये बह्व्यः संस्थाः कार्यं कुर्वन्त्यः सन्ति तत्र अस्माकमपि कश्चन प्रयासः वर्तते तदानीमेव मया इदानीं केवलं तन्त्रयुक्तिः कथं प्रवर्तते इति दृष्टं तदा एव शास्त्रस्य इति नालेज् एक्स्ट्राक्षन् कृते किं करणीयमिति चिन्तितं तदा अयं श्लोकः काले समायाते प्रकृतिः प्रेरयति यदा कालः भवति तदा स्वयमेव आगच्छति प्रकृतिः प्रेरयति शास्त्राणां नवावताराय इदानीं शास्त्राणि सन्ति नवावतारः नाम नालेज् रेप्रसेण्टेशन् नूतनरीत्या रेप्रसेण्टेशन् कथं करणीयमिति ब्राह्मी मुहूर्त इदानीम् अधुना कालः इदानीम् अस्माभिः किं करणीयमित्युक्ते यद् संस्कृतज्ञैः पठ्यते तस्य नूतन आविष्कारः करणीयः तत् कृत्वा सर्वेभ्यः देयः सर्वेषां कृते देयं तेन किं भवति विश्वे सर्वे संस्कृते किम् अस्ति इति ज्ञातुं शक्नुवन्ति इदानीं संस्कृते सर्वमस्ति इति वयं वदामः किमस्ति कोऽपि न जानाति सर्वमस्ति संस्कृते किन्तु सर्वैः तत् किमस्ति इति ज्ञातव्यं चेत् वी हेव् टु वर्क् आन् नालेज् रेप्रसेण्टेशन् एक्चुलि तदर्थं काचित् पद्धतिः अस्ति वा अस्माकं संस्कृतशास्त्रे इत्युक्ते अस्ति इति उत्तरं तदेव अत्र किञ्चिदिव समयः बहु नास्ति तथापि किञ्चिदिव अहं प्रस्तौमि पश्यतु शास्त्र थिङ्किङ्ग् इत्युक्ते कथं शास्त्रकारः चिन्तयति कथं तस्य उपस्थापनं करोति इति पुनः शास्त्र मैनिङ्ग् टेक्स्ट् एक्स्केवेशन् इत्यादिकं वक्तुं शक्यते पुनः शास्त्र मैपिङ्ग् इत्युक्ते इदानीं पश्यन्तु यदि रामायणं भवन्तः स्वीकुर्वन्ति टेक् द रामायण द एण्टैर् रामायण इस् ए महावाक्य इदानीम् अर्णमहोदयेन उक्तं महाभारतं कथं नालेज् एक्स्ट्राक्षन् इत्युक्ते द एण्टैर् महाभारत इस् ए महावाक्य किमर्थम् इत्युक्ते दिस् वन् अध्यायास् आर् कनेक्टेड् नो दिस् किं वदामः एकैकं वाक्यमपि परस्परं कनेक्टेड् भवति तेन किं सम्पूर्णम् एकं कान्सेप्ट् महाभारतं किं ददाति इत्युक्ते एकं कान्सेप्ट् उपस्थापयति अतः दट् इस् ए महावाक्यम् एतादृशं स्वीकरणीयं भवति एवं किम् इति शास्त्र मैपिङ्ग् इत्युक्ते यत्किमपि शास्त्रं स्वीकृत्य तस्य आन्तम् एकैकस्य अपि वाक्यस्य अन्यवाक्येन सह कः सम्बन्धः तत्रापि पदस्य कथं सम्बन्धः कथं तत्र कान्सेप्ट् किं कान्सेप्ट् तत्र उपस्थाप्यते एतादृशं यदि विचारं कुर्मश्चेत् तस्य शास्त्र मैपिङ्ग् इत्युच्यते शास्त्र मैपिङ्ग् एवम् एतादृशं एतत् किमर्थं करणीयं वै शुड् वि डू दिस् किमर्थम् इत्युक्ते इदानीं पश्यन्तु इफ् ऐ रैट् सम्थिङ्ग् मम मनसि किञ्चित् भवति कश्चन सङ्कल्पः भवति किञ्चित् ऐडिया भवति यदि भवन्तः तत् पठन्ति चेत् यु हेव् टु गेट् मी एक्चुलि अदर्वैस् नो यूस् आफ् दट् बुक् नो यदि अहं किञ्चित् वदामि यदि भवन्तः तमेव अर्थं न प्राप्नुवन्ति चेत् मम लेखनस्य किमपि प्रयोजनं नास्ति सो तत् इण्टेण्डेड् मीनिङ्ग् अस्ति खलु तत् उपस्थापनीयं भवति तत्तु पास् आन् करणीयं भवति तत्तु कथं भवति इत्युक्ते तत्र शास्त्र मैपिङ्ग् इति शास्त्र मैपिङ्ग् कथं करणीयम् इत्युक्ते कथं क्रियते इत्युक्ते टु वन् इस् थ्रू तन्त्रयुक्ति एण्ड् सङ्गतिः तन्त्रयुक्तिः एण्ड् सङ्गतिः नाम सम्बन्धः रिलेशन् बिट्वीन् वाक्य अथवा यत्र कुत्रचित् एकं कान्सेप्ट् बिट्वीन् द कान्सेप्ट् आर्थिकं वा भवतु शाब्दिकं वा भवतु वाक्यस्तरे वा अर्थस्तरे वा यत् भवति तन्त्रयुक्तिद्वारा एवं कनेक्ट् क्रियते कान्सेप्चुवल् नेट्वर्क् रेप्रसेण्टेशन् आफ् इण्डिक् शास्त्र इदानीं तु भारतीयशास्त्रम् इति उक्तं किमर्थम् इत्युक्ते इदानीं एतत्तु कुत्र तन्त्रयुक्तिविषये कुत्र अस्ति इत्युक्ते चरकसंहितायाम् आयुर्वेदग्रन्थेषु अपि पुनः अर्थशास्त्रेपि सम्यक् प्रतिपादितमस्ति कथं तन्त्रयुक्तिः प्रवर्तते इति अत्र तन्त्रयुक्तिः नाम तन्त्रयुक्तिः इत्युक्ते तनु विस्तारयति तनोति विस्तारयति इत्यर्थः अर्थः तत्तु तन्त्रयुक्तिः अत्र
युक्तिः नाम युज्यते अथवा सम्बध्यते इति अर्थः अनया तत् तन्त्रयुक्तिः इति कनेक्ट् करोति किमित्युक्ते अत्र वाक्यस्तरे वा अर्थस्तरे वा किञ्चित् यत्किञ्चित् कनेक्ट् करोति दट् इस् तन्त्रयुक्तिः अत्र किं वक्तुं शक्यते इत्युक्ते इदानीम् अर्णव महोदयेन उक्तम् अत्र ट्यागिङ्ग् स्कीम् इत्युक्तं ट्याग् क्रियते इति अत्र नालेज् ट्यागिङ्ग् निमित्तं ये ट्याग्स् भवन्ति दट् इस् तन्त्रयुक्तिः इति वक्तुं शक्यते अत्र अस्माकं शास्त्रकाराः दे हेव् इन्ट्रोड्यूस्ड् फ्यू tagging sets they have introduced few tags actually तदेव तन्त्रयुक्तिः इत्युच्यते उदाहरणम् अत्र पश्यन्तु अस्माभिः महाभाष्ये पुनः योगशास्त्रे योगसूत्रे च एतस्य तन्त्रयुक्तिः कथं भवति कथं शास्त्रं मैपिङ्ग् करणीयम् इति अस्माभिः किञ्चित् कार्यं कृतं तदानीमेव इदानीं मैन्युवली कृतम् अनन्तरं कथं सङ्गणकद्वारा कर्तुं शक्यते इति अर्णब्जी सदृशैः चिन्त्यम् तत्र मैन्युवल् एव सम्यक् इति तेन उक्तं किन्तु मैन्युवल् करणं तु इदानीं तावत् ईज़ि इट्स् नाट् सो ईज़ि अतः किञ्चित् मैन्युवली कृत्वा यु हेव् टु एक्स्टेण्ड् दिस् थ्रू आर्टिफिशियल् इण्टेलिजेन्स् इति अस्माकम् अत्र पश्यन्तु शब्दानुशासनम् इत्यस्य आरम्भे अधशब्दानुशासनमिति महाभाष्यस्य आरम्भे अस्ति तत्तु तु अधिकरणम् इति अस्ति अधिकरणम् इति विषयः तत्र तन्त्रयुक्तिः अस्ति सो वि मार्क् इट् अस् अधिकरणं टापिक् पुनः रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इत्यस्ति तस्य व्याकरणस्य प्रयोजनं किम् इति प्रश्ने तत्र रक्षोहागमलघ्वसन्देहाः प्रयोजनं तत् उद्देशः इति तत्र एकः तन्त्रयुक्तिः एतादृशं यदा अस्माभिः नौन् वर्ब् इत्यादिकं मार्क् क्रियते शब्दानां ट्यागिङ्ग् क्रियते तथैव अस्माभिः ज्ञानस्यापि ट्यागिङ्ग् एवं क्रियते तन्त्रयुक्तिद्वारा एतावता एतत्तु बहु न परिशीलितं इतः परम् एक्चुअली वी हाव् टु डू ए गुड् रिसर्च् आन् दिस् हौ टु ट्याग् दिस् नालेज् एण्ड् हौ टु एक्स्ट्राक्ट् नालेज् एतत्तु इतः परं तत्तु करणीयमस्ति पुनः तत्र किं क्रियते अत्र न्यायसम्बन्धः इति मया लिखितं बट् वी केन् से इट्स् अ सम्बन्धः इट्स् अ रिलेशन् मार्किङ्ग् रिलेशन् कथं भवति इति सम्टैम्स् नो एकस्य वाक्यस्य सम्बन्धः कदाचित् बहु वाक्यानाम् अनन्तरं भवति नो सो देन् हौ डु वी कनेक्ट् दिस् वी केन् कनेक्ट् मैन्युवली बट् वेन् यदा इदानीं पश्यन्तु गूगुल् मध्ये बहु इन्फर्मेशन् उपलब्धमस्ति किन्तु तत्र यद् अस्माकम् अपेक्षितं तत् कथं स्वीकर्तुं शक्यते सो देर् दिस् हेल्प्स् एक्चुलि यदि इष्टमस्ति तदेव प्राप्तव्यं चेत् वी केन् यूस् दिस् अतः सम्बन्धः मार्क् क्रियते दिस् आल्सो कान्सेप्चुवल् ट्यागिङ्ग् एक्चुलि तत्र परामर्शकपरामर्श्यभावः इत्युक्ते सः पाण्डुः अर्जुनस्य पिता इत्युक्ते सः इत्युक्ते कः वी हाव् टु मार्क् दिस् सः टु सम्थिङ्ग् एल्स् सो हौ टु मार्क् दिस् ओके तदा अस्माभिः एवं सम्बन्धः रिलेशनल् मार्क्स् वी केन् यूस् लक्ष्यलक्षणभावः एतादृशं वी हेव् ए लिस्ट् आफ् सम्बन्धः एतत् सर्वं महाभाष्यस्य इदानीं समयाभावात् अहम् अधिकं तु न दर्शयामि भवन्तः अस्माकं सम्भाषा इति कर्णाटकसंस्कृतविश्वविद्यालये अस्माभिः सम्भाषा इति सङ्गणकक्षेत्रे एतत् कार्यं क्रियते सो वि पुट् अण्डर् सम्भाषा नाम सङ्गणकभाषा अथवा संस्कृतभाषा अथवा समीचीना भाषा एवं संवादः इत्यर्थः अतः दट् इस् ओपन् फार् आल् सो यु केन् सी एव्रिथिङ्ग् इस् अप्लोडेड् देर् अत्र पश्यन्तु आल् दीस् आर् तन्त्रयुक्ति एवं यदा सेम् एवं भवति कनेक्षन् पश्यन्तु दिस् टेक्स्ट् नो एण्टैर् टेक्स्ट् विल् बि कनेक्टेड् लैक् दिस् when we mark when we tag the text with महाभारतम् or रामायणम् or महाभाष्यम् अथवा योगसूत्रम् यदि क्रियते चेत् कम्प्लीट् टेक्स्ट् विल् बि कनेक्टेड् पुनः इदानीम् एतस्य भाष्यं चेत् दट् आल्सो केन् बि कनेक्टेड् टु दिस् एवं एकं सम्पूर्णव्याकरणशास्त्रं केन् बि ए सेण्टेन्स् महावाक्यम् एतादृशम् अस्माभिः कनेक्ट् कर्तुं शक्यते सम्पूर्ण मीमांसा इन्क्लूडिङ्ग् व्याख्यानास् कमेण्टरी सम्बन्धः टेक्स्ट् एव्रिथिङ्ग् टुगेदर् केन् बि महावाक्य लैक् दिस् एतादृशम् इतः परं करणीयम् इदानीं जस्ट् वी स्टार्टेड् दिस्
इतः परं किं करणीयम् इत्युक्ते तदेव मया उक्तम् इदानीं मेन्युवलि अस्माभिः क्रियते एतत् तत्तु कथं किञ्चित् एव मेन्युवलि अवश्यं करणीयमेव तदनन्तरं हौ केन् वि एक्स्टेण्ड् हौ केन् वि डू थ्रू आर्टिफिशियल् इण्टेलिजेन्स् कम्प्यूटर् देट् सङ्गणकज्ञैः चिन्त्यं तत् कथं कर्तुं शक्यते इति इस् अ न्यू फील्ड् एक्चुलि पुनः एकम् इदानीं तु शास्त्रग्रन्थेषु एव तन्त्रयुक्तिः एवं शास्त्र मैपिङ्ग् क्रियते तत्तु अन्यग्रन्थेषु कथं कर्तुं शक्यते इत्यपि अस्माभिः चिन्तनीयम् एण्ड् पुनः कथम् अन्यभाषासु अपि विश्वे विद्यमानभाषासु अपि कथम् अस्माभिः उपयोक्तुं शक्यते इत्यपि अस्माभिः चिन्तनीयं पुनः कथं नालेज् एक्स्ट्राक्षन् कृते इदानीं पश्यन्तु यदा गूगल् मध्ये सर्वं हौ केन् वि एक्स्ट्राक्ट् नालेज् वाट् वि नीड् तदपि एतद्द्वारा कथं कर्तुं शक्यते इति फ्यूचर् स्कोप् अस्ति मम एकम् उक्त्वा अहं समापयामि नौ वि से ICT नाम इन्फर्मेशन् एण्ड् कम्युनिकेशन् टेक्नालजि नौ वि हेव् टु कन्वर्ट् दट् इन्टु KCT नालेज् एण्ड् कम्युनिकेशन् टेक्नालजि सो एक्नालजि एतस्य वस्तुतः मूल तत्त्वं तु श्रीनिवास वर्केडि सर् एण्ड् Dr. Sai Sarla this team is working now on this and our SK Foundation also supported us and obviously my students Pushpa, Chaitanya, Srividya and others our team is working on this and I acknowledge all here. Thank you.